నారాయణీయం దశకం 97 त्रैगुण्याद्भिन्नरूपं भवति हि भुवने हीनमद्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म च आहारभेदाः त्वत्क्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वं प्राहुर्नैगुण्यनिष्ठं तदनुभजनतो मंक्षु सिद्धो भवेयम् त्वय्येवन्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमाना स्पर्धासूयादिदोषः सततमखिल भूतेषु सम्पूजये त्वाम् त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिम् कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञं तं चैनं भक्तियोगं दृढयितु मयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धं मार्कण्डेयो हि पूर्वं गणकनिगदित द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव बटनिवहैर्द्रावयामासमृत्युम् मार्कण्डेयचिरायुः सकलु पुनरपि तत्परः पुष्पभद्रा तीरे निन्ये तपस्यन् नतुलसुखरतिः पुषट्तु मन्वन्तराणि देवेन्द्रः सप्तमस्तं सुरयुवतीं मरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैः न तु पुनरस्यकत्वज्जनं निर्जयेत् कः प्रीत्या नारायणाख्यः त्वमथ नरसकः प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवृणोद्भक्ति तृप्तान्तरात्मा माया दुःखान विज्ञस्तदपि मृगयते नूनमाचर्यहेतोः याते त्वय्या सुवाता कुलजलदगलत्तोयपूर्णातिगूर्णत् सप्तार्णो राशिमग्ने जगति सतु जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्षिष्टदूरे वटदलशयनं कञ्चिदाचर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकं दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौघम् भूयोऽपि श्वासवातैर्बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदाधा श्लेष्टु कामस्त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत् गौर्या सार्धं तदग्रे पुरभिदथ गतस्त्वत्प्रियप्रेक्षणार्दी सिद्धानेवास्य दत्त्वा स्वयमयमजरा मृत्युता दीन्गतोऽभूत् एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रयात्मकस्त्वं ननु सकलनियन्तेति सुव्यक्तमासीत् त्र्यंसेऽस्मिन् सत्यलोके विधिहरिपुरबिन्मन्दिराण्योर्ध्वमूर्ध्वं
ते भोप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणां भवस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात्। सर्वं श्रीकृष्णार्पणमस्तु।